देवी नारायणीयं दशकं 1 यस्मिन्निदं यदिदं यदस्मात् उत्तीर्णरूपमपि पश्यति यः समस्तं नो दृश्यते च वचसां मनसश्च दूरे यद्वादि चादिमहसे प्रणमामि तस्मै न स्त्री पुमान् न सुरदैत्यनरादयो न क्लीबं न भूतमपि कर्म गुणादयश्च भूमं स्वमेव सदनाद्यविकार्यनन्तं सर्वं त्वया जगदिदं विततं विभाति रूपं न तेऽपि बहुरूपभृतात शक्तिः नाट्यं तनोषि नटवत् खलु विश्वरङ्गे वर्षाणि ते सरसनाट्यकलाविलीन भक्ता अहो सहृदया क्षणवर्णयन्ति रूपानुसारि खलु नाम ततो बुधैस्त्वं देवीति देव इति चासि निगद्यमाना देव्यां त्वयीर्यस उमा कमला तवाग्वा देवे तु षण्मुख उमापतिरच्युतो वा त्वं ब्रह्मशक्तिरपि दातृरमेश रुद्रैः ब्रह्माण्डसर्गपरिपालनसंहृतिश्च राज्ञैव कारयसि शुभ्रुनिजाज्ञयैव भक्तेषु अनन्यशरणेषु कृपावती च माता करोति तनयस्य कृते शुभानि कर्माणि तस्य पतने भृशमेति दुःखं वृद्धौ सुखं च तव कर्म नापि दुःखं त्वं एव कर्मफलदा जगदां विधात्री सर्वत्र वर्षसि दयामत एव वृष्ट्या सिक्तः सुबीज इव वृद्धिमुपैति भक्तः दुर्बीजवद्व्रजति नाशमभक्त एव त्वं निर्गुणा न विषमा न च लोकमातः सर्वोपरीश्वरि विभाति सुधा समुद्रः तन्मध्यतः परिवृते विविधैः सुदुर्गैः चत्रायिते त्रिजगतां भवती मणिद्वीपाख्ये शिवे निजपदे हसिताननास्ते यस्ते पुमान् न विदधाति महत्त्वमुच्चैः यो नामगायति शृणोति च ते विलज्जः यश्चादनोति वृषमात्मनिवेदनं ते सस्वानि अगाणि विदुनोति यथा तमूर्खः त्वां निर्गुणां च सगुणां च पुमान् विरक्तः जानाति किञ्चिदपि नो विषयेषु सक्तः ज्ञेया भवत्वमिह मे भवतापहन्त्रीं भक्तिं ददस्व वरदे परिपाहि मां त्वं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय देवी नारायणीयं दशकं 2 रणेषु दैत्येषु हतेषु देवाः पुरा प्रहृष्टा सहदातृशर्वाः यक्षवो यज्ञपतिं विनीताः प्रपेदिरे विष्णुमनन्तवीर्यं दृष्ट्वा च निद्रावशगं प्रभुं तम् अदिज्य चापाग्रसमर्पितास्यम् आश्चर्यमापुर्विबुधा न कोऽपि प्राबोधयत्तं खलु पापभीत्या हरेस्तदानीम् अजसृष्टवम्र्या मुखार्पणा कुञ्चितचापमौर्वी
भग्नादनुश्चार्जवम् आपसद्यः तेनाभवत्सोऽपि निकृत्तकण्ठः कायात् शिरस्तुत्पतितं मुरारेः पश्यत्सु देवेषु पपातसिन्धौ चेतसुराणां कथने निमग्नं हाहेति शब्दः सुमहानभूच किमत्र कृत्यं पतिते हरौणः कुर्मः कथं वेति मिथो ब्रुवाणान् देवान् विधाताः भवेन्न कार्यम् अकारणं दैवमहो बलीयः ध्यायेत देवीं करुणार्द्रचित्तां ब्रह्माण्डसृष्ट्यादिकहेतुभूतां सर्वाणि कार्याणि विधास्यते नः सा सर्वशक्ता सगुणा गुणा च इत्यूचुष प्रेरणया विधातुः त्वामेव वेदानुनुवुः सुराश्च दिवि स्थिता देवगणांस्त्वमाथ भद्रं भवेद्वो हरिणे दृशेन दैत्यो हयग्रीव इति प्रसिद्धः मयैव दत्तेन वरेण वीरः वेदान् मुनींश्चापि हयास्य मात्रवध्यो वृषं पीडयति प्रभावात् दैवेन कृतं हरिशीर्षमध्य संयोज्यतां वाजिशिरोस्य काये ततो हयग्रीवतया मुरारिः दैत्यं हयग्रीवमरं निहन्ता त्वामेव मुक्त्वा सदयं तिरोधाः त्वष्ट्राकबन्धे अश्वशिरो मुरारेः संयोजितं पश्यति देवसङ्घे हयानन श्रीहरिरुत्थितोऽभूत् दैत्यं हयग्रीवमहं हयास्यः रणे मुरारिस्त्वदनुग्रहेण सदा जगन्मङ्गलदे त्वदीयाः पतन्तु मे मूर्ध्नि कृपाकटाक्षाः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। जय आदिपराशक्ति की जय। देवी नारायणीयं दशकं 3। जगत्सु सर्वेषु पुरा विलीनेषु एकार्णवेशेषधनौ प्रसुप्ते हरो सुरारे मधुकैटभाख्यो महाबलावप्सु विजकृतुर्द्वौ समासहस्रं यतचित्तवृत्ति वाग्बीजमन्त्रं वरदे जपन्तौ प्रसादिताया असुरो भवत्याः स्वच्छन्दमृत्युत्वमवापतुस्तौ एकाम्बुधौ तौ तरणोर्विमाले निमज्जनोन्मज्जनकेलिलोलौ यदृच्छया वीक्षितमज्जयोनिं रणोत्सुकौ चतुरिद्धगर्वौ पद्मासनं वीरवरोपभोग्यं न भीरुभोग्यं न वराकभोग्यं मुञ्चेदमध्यैव न यासि चेत्त्वं प्रदर्शयस्वं युधि शौर्यवत्वम् इदं समाकर्ण्य भयाद्विरिञ्चः सुषुप्तिनिष्पन्दममोघशक्तिं प्रबोधनार्थं हरिमिद्धभक्त्या तुष्टावनैव जलदम्बुजाक्षः
अस्मन्दता त्वस्य कयापि शक्या कृतेति मत्वा मतिमान् विरिञ्चः प्रबोधयैनं हरिमेव मुक्त्वा स्तोत्रैर्विचित्रैर्भवति मनौषीत् नुतिप्रसन्नाब्जभवस्य तूर्णं निःसृत्य विष्णो सकलाङ्गतस्त्वं दिवि स्थिता तत्क्षणमेव देवः निद्राविमुक्तो हरिरुत्थितोऽभूत् अतैष भीतं मधुकैटभाभ्यां विरिञ्चमालोक्य हरिर्जगाद अलम्भयेनाहमिमौ सुरारी हन्तास्मि शीघ्रं समरेऽत्र पश्य एवं हरो वक्तरि तत्र दैत्यौ रणोत्सुको प्रापदुरिद्धगर्वौ तयोरविज्ञाय बलं मुरारिः युद्धोद्यतोऽभूदजरक्षणार्थं बिभे विरागादिमहारिपुभ्यः जेतुं यतिष्ये अहमिमान् सुशक्तान् तदर्धशक्तिं मम देहि नित्यं निद्रालसोमा च भवानी मातः काळी काळी महाकाळी भद्रकाळी नमोऽस्तु ते कुलं च कुलधर्मं च मां च पालय पालय सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरे नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय। देवी नारायणीयं दशकं 4। त्वं तामसी सुप्तरमाधवाङ्गजा श्यामारुचा मोहनताम्रलोचना ये कार्णवे घोररणोत्सुकान् हरिं दैत्यौ च तौ स्मेरमुखी समैक्षताः पश्यत्यजे बाहुरणं मुरारिणा कृत्वा मधुश्रान्तिमवापसत्वरम् अभ्येत्य युद्धं कुरुते स्म कैटभः श्रान्ते च तस्मिन् अकृताहवं मधुः एवं मुहुः सङ्गरविश्रमावुभौ पर्यायतो वर्षसहस्रपञ्चकं ग्लानिं विना चक्रतुरच्युतक्लमादे विश्रान्तिमिच्छन्नसुरौ जगादतौ श्रान्तेन भीतेन च बालकेन च प्रभुः पुमानैव करोति संयुगं मध्ये रणं द्वौ कृतविश्रमौ युवाम् एकः करोम्येव निरन्तराघवम् ज्ञात्वा हरिं श्रान्तमुभौ विदूरतः संतस्ततुर्विश्रमसौख्यवांस्ततः त्वामेव तुष्टाव कृपातरङ्गिणीं सर्वेश्वरीं दैत्यजयाय माधवः देवी प्रसीदै शरणे जितोऽस्म्यहं दैत्यद्वयेनाब्जभवं जिगांसुना सर्वं कटाक्षैस्तव साध्यमत्र मां रक्ष इति वक्तारम् अभाषता हरिं युद्धं कुरु त्वं जहितौ मया वृषं सम्मोहितौ वक्रदृशेत्ययं त्वया सञ्चोदितो हृष्टमनामहार्णवे तस्थौ रणायाय यतुश्च दानवौ भूयोऽपि कुर्वन् रणमच्युतो हसन् कामातुरौ ते मुखपद्मदर्शनात् तावाहतुष्टोऽस्मि अतुलौ रणे युवां ददाम्यहं वां वरमेष वाञ्छितम् तावु चतुर्विद्धि हरेण याचकौ आवां ददावस्तव वाञ्छितं वरं नासत्यवाचौ स्वयितीरितो हरिः
त्वां संस्मरन् शत्रुजिगीषया ब्रवीत् मह्यं वरं यच्छतमद्य मे यतो वध्यो युवां स्यान्तम् इतीरितावुभौ दृष्ट्वाप्सुलीनं सकलं समूचतुः त्वं सत्यवाङ्नौ जहि निर्जले स्थले अस्त्वेवमित्यधृतवाङ्मुधा हरिः स्वोरौ वृतावुर्णमिते जलोपरि कृत्वा ऋणा तच्चिरसि तदाचिनत् स्वच्छन्दमृत्युत्तव मायया हतौ द्वेषश्च रागश्च सदा ममाम्बिके दैत्यो हृदि स्तोत्रविवेकमाधवः आभ्यां करोत्येव रणं जयत्वयं तुभ्यं महाकाळि नमः प्रसीद मे नमस्ते शरण्ये शिवे चानुकम्पे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वन्द्यपादारविन्दे नमस्ते जगद्धारिणि त्राहि दुर्गे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय।